यो हिजोबाट चल्दै गरेको विषय केही भन्दैछु। यसले यो चतुर्थाश्रमको एउटा वृद्ध व्यक्ति हो कोही, सन्यासीले भिक्षा लिएर मागेर जीवन चलाउनु पर्छ शास्त्रले भन्छन्। मैले 2 घन्टाको कमसेकम भिक्षा माग्दैछु आज। रुचि नभए पनि, कोच्याएर भए पनि, रुचिले भए पनि तपाईहरुले 2 घन्टा समय दिनुहोला। अस्तु। श्री शैलेश दयापात्रं धीभक्त्यादिगुणार्णवं यतीन्द्रप्रवणं वन्दे रम्यजामातरं मुनिं लक्ष्मीनाथसमारम्भां नाथयामुनमध्यमाम् अस्मदाचार्यपर्यन्तां वन्दे गुरुपरम्पराम्। श्रीमद्भागवतार्थमर्मविशदीकारप्रवीणं गुरुं वेदान्तो भयतात्विकार्थनिपुणं सन्न्यायरत्नाकरं गोपालं च सुखं नमामि सततं सन्मन्त्रमन्त्रार्थदं। लक्ष्मीनाथपदारविन्दमभयं मद्रक्षकं संभजे। विषय अनन्त। हिजोबाट हामीले संक्रान्तिका 2082 संक्रान्तिका दिनबाट प्रारम्भ गरेको विषय त्यसै मेलाबाट अगाडि बोल्दैछु। अनन्त स्थिर सम्झिनु सबैले। अनन्त स्थिर सुख शान्ति चाहने व्यक्ति जति सबैले जान्न अत्यन्त आवश्यक भएका विषयहरू प्रातः नित्यानुसन्धानबाट बताइँदैछन्। कराग्रे वसते लक्ष्मी करमध्ये सरस्वती करमूले स्थितो ब्रह्मा प्रभाते करदर्शनम समुद्रवसने देवी पर्वतस्तनमण्डिते विष्णुपत्नी नमस्तुभ्यं पादपर्शं क्षमस्व मे। उत्तिष्ठ ब्रह्मणस्पते देवेन्तस्ते मय उपप्रयन्तमरुतः सुदानवेन्द्रप्रासुर्भवा सखा। मैले अड्केँ भने भनिदिनु, सघाइदिनु कसैले। भवा सखा पशुरणीयो विभु रसि प्राणे त्वमसि सन्धाता ब्रह्मन् त्वमसि विश्वश्रेण तेजोदास्तमसि अग्नेः वर्चोदास्तमसि सूर्यस्य द्युम्नोदास्तमसि चन्द्रवसः उपयामग्रहीतोऽसि ब्रह्मणे त्वामहसे ॐ इत्यात्मानं युञ्जीत। एतद्वै महोपनिषदं देवानां गुह्यं य एवं वेद स्वर्गलोकमेति। अहमिदमविवेद्मीत्यात्मविद्योर्विभेदेदि भवति तदैकं बाह्यमप्येकमस्तु प्रमितिरविमृषा शर्मे अविच्छत्तवादेतेति तदविचारं दीर्घवस्वन्मतायुः। हामीले आजभन्दा पहिले नै बताएका 2-3टा ग्रन्थमा प्रातः कालमा ब्रह्म मुहूर्तमा, उसकाल ब्रह्म मुहूर्त अर्थात् उज्यालो हुनुभन्दा 4 घडी पहिले नै बिस्तरबाट उठेर हस्तपाद आदि शुद्धि गरेर बिस्तरैमा आएर बसेर त्यो यसले बताएका ग्रन्थबाट अथवा कसैबाट तपाईहरुले जान्नुभएका अनुसार पहिली मानसिक समाराधना भगवानको गर्नुपर्दछ। भागवतजीको आज्ञा छ, त्यो पहिली चाहिन्छ भनेर भगवान सुखदेव स्वामीले व्यासले बताइ बक्सेको छ। प्रमाण तपाईहरुले जान्नुभएको छ भागवत पढेकाले। त्यस्तो मानसिक समाराधना सकेपछि तुरुन्तै अगाडि प्रातः नित्यानुसन्धान गर्नुपर्दछ। त्यही बसेर जस्तै
उत्तिष्ठ ब्रह्मणस्पते देवयन्तस्त्वेव उपप्रयन्तमरुतसुधानव इन्द्रप्रासुर्वा सखा ग्रहाग्रस्ते गजेन्द्रैर्वति सर्वसंतार्क्ष्यमारु यदा वनव्याघूर्णन्मल्लभूषावसनपरिकरो मेघगम्भीरघोषः आविभ्राणौ रथाङ्गं सर्वचिमवयं शङ्खचापौ सखेटौ हस्तैकौमोदकीमप्यवतु हरिरसावं वसां सम्मतेरनः नक्राक्रान्ते करीन्द्रे मुखरितनयने मूलमूलेति खिन्ने नाहं न चाहं न च भवति पुनस्तादृशो मादृशेषु इत्येवं त्यक्तहस्ते सपदि सुरगणे भावशून्ये समस्ते मूलं यत् प्रादुरासीत् सदिशतु भगवान् मङ्गलं सन्ततं नः प्रातस्मरामि भववीति मार्तिशान्त्यै नारायणं गरुडवाहनमब्जराभं ग्रहाविभूतमदवारणमुक्तिहेतुं च ग्रायुधं तरुणवारिजपत्रनेत्रं प्रतर्भजामि भजताम् अभयङ्करन्दं प्रसर्वजन्मकृतपापभयापनोत्यै योग्राहवक्त्रपतिताङ्घ्रिकचन्द्रघोरशोकप्रणाशनकरो धृतसङ्गचक्र प्रतर्नमामि मनसा वचसा च मूर्ध्ना पादारविन्दयुगलं परमस्य पुंसः नारायणस्य नरकारणवतारणस्य पारायणप्रवरविप्रपरायणस्य श्लोकत्रयमिदं पुण्यं प्रातरुत्थाय पठेत् लोकत्रयगुरुस्तस्मै दद्यात् आत्मपदं हरिः सत्संगात् भवनिस्पृहो गुरुमुखात् सम्प्रपद्यात्मवान् प्रारब्धं परिभुज्य कर्म सकलं प्रक्षीणकर्वान्तरः न्यासादेव निरङ्कुशेश्वरदया निर्लोनमायान्वयो हर्दानुग्रहलब्धमध्यधवनीद्वारा द्वैर्निर्गता मुक्तोर्चिदिनपूर्वपक्षषडुदङ्गमासाब्दवातां सुमद्ग्लौ विद्युद्वरुणेन्द्रधात्रिमहितसीमान्तसिन्ध्वा प्लुतः श्रीवैकुण्ठमुपेत्य नित्यवजडं तस्मिन् परब्रह्मणः सायुज्यं समवाप्यनन्दति चिरं तेनैव धन्यः पुमान् कूर्मादिन्दिव्यलोकांस्तदनुमणिमयं मण्डपं तत्र शेषं तस्मिन् धर्मादिपीठं तदुपरि कमलं सामरग्राहिणीयुष्या विष्णुं देवी विभूषायुधगणमरगं पादुके वैनतेयं सेनेशं द्वारपालान् कुमुदमुखगणान् विष्णुभक्तान् प्रपद्ये सभ्यं पादं प्रसार्य आश्रितदुरितहरं दक्षिणं कुञ्चयित्वा चानुन्यधाय सभ्येतरवितरभुजं नागभोगे निधाय पश्चाद्बाहुद्वयेन प्रतिभटसमने धारयन् शङ्खचक्रे देवी भूम्यादिदृष्टो वितरतु जगतां शर्म वैकुण्ठनाथः हरिः ॐ पूर्णमदः पूर्णमिदं पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते हरिः ॐ शान्ति शान्ति शान्तिः वन्देऽहं वरदार्यन्तं वत्साभिजनभूषणं वाच्यामृतप्रदानाद्य सञ्जीवयति मामपि उद्यद्भानुसहस्रवत्सरपरव्यमास्पदं निर्मलज्ञानानन्दघनस्वरूपमवलज्ञानादिभिषड्गुणैः दुष्टं सूर्यजनाधिपं धृतरथाङ्गाब्जं सुभूषोज्ज्वलं श्रीभूषेव्यमनन्तभोगिनिलयं श्रीवासुदेवं भजे आमोदे भुवने प्रमोदौत संवदे च सङ्कर्षणं प्रद्युम्नं च तथा अनिरुद्धमपि तान् सृष्टिस्थितिः चाप्यान् कुर्बाणानातिमगे षड्गुणवतायादिग्मां श्रीयुग्मात्मकैर्व्यूहाधीशितवासुदेवममितं क्षीराधिनाथं भजे वेदान्वेषणमन्दराद्रिभरणस्मोद्धारणस्वाश्रितप्रह्लादवनभूमिवीक्षणजगद्विक्रन्तयो यद्गृहः दुष्टक्षत्रनिवर्हणं दशमुखाद्युन्मूलनं कर्षणं कालिन्द्यातिपापकं सनिधनं यत्क्रीडितं तं नमः यो नो देवादिचतुर्विधेष्टुजनिषु ब्रह्माण्डकोशान्तरे संभक्तेषु चराचरेषु निवसनास्ते सदान्तर्बहिः विष्णुं तं निखिलेशणुतरं भूयस्सु भूयस्तरं स्वङ्गुष्ठप्रमितं च योगी हृदये स्वासीनमीशं भजे श्रीरङ्गस्थलवेङ्कटाद्रिकरीयर्यादौ सतेष्टोत्तरे स्थाने ग्रामनिकेतने सदा सान्निध्यमाशयदुषयार्चारूपिणमर्चकाभिमतितः स्वीकुर्वते विग्रहम् पूजां चाखिलवाञ्छितान् वितरते श्रीशाय तस्मै नमः प्रातर्विष्णोः परत्वादिपञ्चवस्तुतिमुत्तमां पठन् प्राप्नोति भगवद्भक्तिं वरदनिर्मितां यस्यद्विरदभक्त्राद्यापारिषद्यापरः विघ्नं निघ्नन्ति सततं विसुक्षेण उत्तमाश्रय स्फुरत्सहस्रारशिखादितीव्रं सुदर्शनं भास्करकोटितुल्यं सुरद्दिं सम्प्राणिविनाशे विनोच्चक्रं सदां शरणं प्रपद्ये
विष्णोर्मुखोत्थानिलपूरितस्य यस्य धनुर्दानवदर्पहन्ता तं पाञ्चजन्यं सतिकोटिशुभ्रं शङ्खं सदां शरणं प्रपद्ये हिरण्मयं मेरुसमानसारां कौमोदकीं दैत्यकुलिकहन्त्रीं वैकुण्ठपामाग्रकराविमृतां कदां सदां शरणं प्रपद्ये रक्षोऽसुराणां कठिनोग्रकण्ठच्छेदक्षरक्षोणितदिग्दधारं तं नन्दकं नाम हरेः प्रदीप्तं खड्गं सदां शरणं प्रपद्ये यज्ञानिनादश्रवणसुराणां चेतांसि निर्मुक्तभयानि सद्य भवन्ति दैत्याः शनिवाणवर्षि सारङ्गं सदां शरणं प्रपद्ये इमं हरेः पञ्चमहायुधानां स्तवं पठेद्योनुदिनं प्रभाते समस्तदुःखानि भयानि सद्य पापानि नश्यन्ति सुखानि सन्ति वनेरणे शत्रुजलाग्निमध्ये दृच्छयापत्सु महावयसु इदं पठमस्तोत्रमनाकुलात्मा सुखी भवेत्तत्कृतसर्वरक्षः सशङ्खचक्रं सगदासि सारङ्गपीताम्बरं कौस्तुभवत्सस्यन्नं श्रिया समेतो जुरस्वविताङ्गं विष्णुं सदां शरणं प्रपद्ये जले रक्षतु बारः स्थले रक्षतु वामनाटव्यं नारसिंहस्य सर्वतः पातु केशव सखा मे गोपाय प्रहितु ब्रह्मणस्पतिः प्रतिपेतु सुधृता अच्छा वीरं नार्यं पङ्क्तिरादसं देवाय ज्ञं नयन्तु नः हरि ओं शान्ति शान्ति शान्तिः वसुदेवसुतं देवं कंसचाणूरमर्दनं देवकी परमानन्दं कृष्णवन्दे जगद्गुरुमतशीपुष्पसङ्कासमाहारनुपुरशोभितं रत्नकङ्कणकेयूरं कृष्णवन्दे जगद्गुरुं कुटिलालकसंयुक्तं पूर्णचन्द्रनिभाननं विलसत्कुण्डलधरं कृष्णवन्दे जगद्गुरुं मन्दारगन्धसंयुक्तं चारुहासं चतुर्भुजं बर्हिं झावचूडाङ्गं कृष्णं वन्दे जगद्गुरुम् उत्फुल्लपद्मपत्राक्षं नीलजीमूतसन्निभं यादवानं शिरोरत्नं कृष्णं वन्दे जगद्गुरुं रुक्मिणी केलिसंयुक्तं पीताम्बरशोभितमवाप्ततुलसीगन्धं कृष्णं वन्दे जगद्गुरुं गोपिकानां कुचद्वन्द्वकुङ्कुमाङ्कितवक्षस्थं श्रीनिकेतमाय साधुं कृष्णं वन्दे जगद्गुरुं श्रीवत्साङ्कं महोरस्कं वनमाला विराजितं शङ्खचक्रधरं देवं कृष्णं वन्दे जगद्गुरुं कृष्णाष्टकमिदं पुण्यं प्रातरुद्धाय पठेत् कोटिजन्मकृतं पापं स्मरणेन विनश्यति वन्दे पद्मकरां प्रसन्नवदनां सौभाग्यदां भाग्यदां हस्ताभ्यामभयप्रदां मणिगणैर्नानाविधैर्भूषितां भक्ताभीष्टफलप्रदां हरिहरब्रह्मादिभिः सेवितां पार्श्वे पङ्कजशङ्खपद्मनिधिभिर्युक्तां सदा शक्तिः सरसिजनिलये सरोजहस्ते धवलतरां शुभगन्धमाल्यशोभे भगवति हरिवल्लभे मनोज्ञे त्रिभुवनभूतिकरी प्रसीद मह्यम् ॐ प्रकृतिं विकृतिं विद्यां सर्वभूतहितप्रदां श्रद्धां विभूतिं सुरभिं नमामि परमात्मिकां वाचं पद्मलयां पद्मां शुचिं स्वां सदां सुधां धन्यां हिरण्मयं लक्ष्मीं नित्यपुष्टां विभावरीम् अदितिं च दितिं दीप्तां वसुधां वसुधारण्यं नमामि कमलां कान्तां क्षमां क्षीरोदसम्भवाम् अनुग्रहप्रदां बुद्धिम् अनघां हरिवल्लभाम् अशोकाम् अमृतां दीप्तां लोकशोकविनाशिनीं नमामि धर्मनिलयं करुणां लोकमातरं पद्मप्रियां पद्महस्तां पद्माक्षीं पद्मसुन्दरीं पद्मोद्भवां पद्ममुखीं पद्मनाभप्रियां रमां पद्ममालाधरां देवीं पद्मिनीं पद्मगन्धिनीं पुण्यगन्धां सुप्रसन्नां प्रसादाभिमुखीं प्रभां नमामि चन्द्रवदनां चन्द्रां चन्द्रसहोदरीं चतुर्भुजां चन्द्ररूपां इन्दिरामेन्दुशीतलाम् आह्लादजननीं पुष्टिं शिवां शिवकरीं सतीं विमलां विश्वजननीं तुष्टिं दारिद्र्यनाशिनीं प्रीतिपुष्करिणीं शान्तां शुक्लमाल्याम्बरां प्रियां भास्करीं बिल्वनिलयां वरारोहां यशस्विनीं वसुन्धराम् उदाराङ्गां हरिणीं हेममालिनीं धनधान्यकरीं सिद्धिं श्रेण सौम्यां शुभप्रदां निर्भयस्मगतानन्दां वरलक्ष्मीं वसुप्रदां शुभां हिरण्यप्राकारां समुद्रतनयां जयां नमामि मंगलां देवीं विष्णुभक्तिस्थलस्थितां विष्णुपत्नीं प्रसन्नाक्षीं नारायणसमाश्रितां दारिद्र्यध्वंसिनीं देवीं सर्वोपद्रववारिणीं नवदुर्गां महाकालीं ब्रह्मविष्णुशिवात्मिकां त्रिकालज्ञानसम्पन्नां नमामि भुवनेश्वरीं लक्ष्मीं क्षीरसमुद्रराजतनयां श्रीरङ्गधामेश्वरीं दासीभूतसमस्तदेववनितां लोकैकदीपाङ्कुरां श्रीमन्मन्दकटाक्षलब्धविभव ब्रह्मेन्द्रगङ्गाधरां त्वां त्रैलोक्यकुटुम्बिनीं सरसिजां वन्दे मुकुन्दप्रियां मातर्नमामि कमले कमलायताक्षि श्रीविष्णुहृत्कमलवासिनि विश्वमातः क्षीरोदजे कमलकोमलगर्भगौरी लक्ष्मी प्रसीद सततं नमतां शरणे श्रीराम राम रामेति रमे रामे मनोरमे
सहस्रनाम तत्तुल्यं रामनामवरानने श्रीराम राम रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्यं रामनामवरानने श्रीशुक उवाच एवं व्यवसितो बुद्ध्या समादाय मनोहृदि जजाप परमं जापिं प्राग्जन्मननिषिद्धं गजेन्द्र उवाच ओं नमो भगवते तस्मै तच्चिदात्मकं पुरुषायादिबीजाय परेशाय विधीमहि अस्मिन्निदमेतच्चेदं यनेदं य इदं स्वयं योऽस्मात् परस्माच्च परस्तं प्रपद्ये स्वयं भुवं यः स्वात्मनीदं निजमाय अर्पितं क्वचिद् विभातं क्वचित् तत्तिरोहितम् अविद्धदृक्साक्षि वयं तदीक्षते स आत्ममूलो मां परात्परः कालेन पञ्चत्वमितेषु कृतृष्णसु लोकेषु पालेषु सर्वहेतुषु तमस्तदासीद् गहनं गभीरं यस्तस्य पारे विविराजते विभुः न यस्य देवाहुषाय पदं विदुर्जन्तुः पुनः को रतिगन्तुमीरितुं यथा नटस्याकृतिभिर्विचेष्टतो दुरत्यनुक्रमणसमावतु दिदृक्षभोयस्य पदं सुमङ्गलं विमुक्तसङ्घामनयसु साधवचरन्त्यलोकव्रतमव्रणं वने भूतात्मभूतासुरिदसमे गतिः न विद्यते स जन्म कर्म वा न नामरूपे गुणदोषैव तथा विलोकाप्य संभवायः स्वमाया तन्दनुकालमृच्छति तस्मै नमः परेशाय ब्रह्मणेऽनन्तशक्तये अरूपाय रूपाय नमः आश्चर्यकर्मणे नमः आत्मप्रदीपाय साक्षणे परमात्मने नमो गिरां विदूराय मनुष्यस्यदशामपि सत्त्वेन प्रतिलभ्याय नैष्कर्मेण विवस्थिता नमः कैवल्यनाथाय निर्वाणसुखसंविदे नमः शान्ताय घोराय मूढाय गुणधर्मिणे निर्विशेषाय साम्याय नवज्ञानघनाय च क्षेत्रज्ञाय नमस्तुभ्यं सर्वाध्यक्षाय साक्षणे पुरुषाय आत्ममूलाय मूलप्रकृताय नमः सर्वेन्द्रियगुणद्रष्टरे सर्वप्रत्ययहेतवे सदक्षाय युक्ताय सदाभासाय ते नमः नमो नमस्ते अखिलकारणाय निष्कारणाय अद्भुतकारणाय सर्वागमनाय महार्णवाय नमोपवर्गाय परायणाय गुणारणचन्नचतुष्मपाय तत्शुभविसूर्जितमानसाय नैष्कर्म्य भावेन विवर्जितागम स्वयं प्रकाशाय नमस्करोमि मातृक्प्रपन्नपशुपाशविमोक्षणाय मुक्ताय भूरि करुणाय नमोलयाय स्वांसेन सर्वतनुभृन्मनसि प्रतीतप्रत्यग्दृशे भगवते प्रियते नमस्ते आत्मात्मजाप्तगृहवित्तदने सुशक्तिर्दुष्प्रापणाय गुणसङ्गविवर्जिताय मुक्तात्मभिस्वहृदय परिभाविताय ज्ञानात्मने भगवते नमईश्वराय यम धर्मकामार्थविमुक्तिकामः यम भजन्त इष्टं गतिमाप्नुवन्ति किन्त्वाशिषो रात्यविदेहमव्ययम् देयम् अपि राति किन्त्वाशिषो रात्यविदेहमव्ययं करोतु मे तभृदयो विमोक्षणम् एकान्तिनो यस्य न कञ्चनार्थं वाञ्छन्ति एव भगवत्प्रपन्नाः अत्यद्भुतं तच्चरितं सुमङ्गलं गायन्तानन्दसमुद्रमग्नाः तमक्षरं ब्रह्म परं परेशमव्यक्तमाध्यात्मिकयोगगम्यम् अतीन्द्रियं सूक्ष्ममिवातिदूरमनन्तमाद्यं परिपूर्णमीडेयस्य ब्रह्मदयो देवाभेदालोकाश्चराचराः नामरूपविभेदेन फल्या च कलया कृता यथार्थिशोऽग्निः सवितुर्गवस्तयो निर्यन्ति संयन्ति सकृतिस्वरोतिषः तथा यतोऽयं गुणसम्प्रवाह बुद्धिर्मनखानि शरीरसर्गः सबै न देवासुरमर्ततिर्यं न स्त्री न षण्डो न पुमान् न जन्तु नायं गुणकर्म न सन् न चासन् निजदशेषो जयता दशेषः जिजीविषेणाहमिह मया किमन्तर्वैश्चाभृतयो हयोन्या इच्छामि कालेन न यस्य विप्लवस्तस्यात्मलोकावरणस्य मोक्षं सोऽहं विश्वसिद्धं विश्वम् अविश्वं विश्ववेदसं विश्वात्मानमजं ब्रह्म प्रणतोऽस्मि परं पदम् योगरन्धितकर्माणो हृदि योगविभाविते योगिनो वयं प्रवसन्ति योगेशं तौ नतोऽस्म्यहं नमो नमस्तुभ्यमसह्यवेगशक्तित्रयाय अखिलधिगुणाय प्रपन्नपालाय दुरन्तशक्ताय कदेन्द्रियाणां मनवाप्य वर्तमाने नायं वेद स्वमात्मानं यच्छक्त्यां धिया तं तं दुरत्यय महात्म्यं भगवन्तमितोऽस्म्यहं श्रीशुक उवाच एवं गजेन्द्रमुपवर्णितनिर्विशेषं प्रमादयो विविधलिङ्गभेदाभिमानः नैते निखिलात्मकत्वात् तत्राखिला अखिला अमरमयो हरिराविरासित तं तद्वदार्थमुपलभ्य जगन्निवासस्तोत्रं निशम्यति विजयसहस्रस्तुवद्भिः छन्दोमयेन गरुडेन संहूयमानश्चक्रायुधो भगवता श्वेतो गजेन्द्रः सोऽन्तःसरसिर्वलेन गृहीतार्थो दृष्ट्वा गरुत्वति हरिं खौपत्तचक्रम् उदक्षिप्य साम्बुजकरं गिरमः कृष्णनारायण अखिलगुरो भगवन्नमस्ते तं वीक्ष्य पीडितमजः सहसावतीर्य सग्रहमासु सरसकृपयोज्जहार
ग्रहात् विपाटितमुखात् हरिणागचन्द्रं सपश्यतां हरिरमो मदश्रियाणाम् इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायाम् अष्टमस्कन्धे गजनरपक्षिणे तृतीयोऽध्यायः। हराय नमः। गजेन्द्रो भगवत्प्रसाद विमुक्तो अज्ञानबन्धनात् प्राप्तो भगवतो रूपं पीतवासा चतुर्भुजः एवं स्तुवन्त्यनेनाङ्गप्रतिबुद्धनिशाते तेषां प्राणते चाहं ददामि विमलां मतिं। श्रीमान वेंकटनाथार्य कवितार्किकेसरी वेदांताचार्यवर्यो मे सन्निधत्तां सदा हृदि यतीश्वर शृणु श्रीमन्कृपया परया तव मम विज्ञापनमिदं विलोक्य वरदं गुरुम् अनादिपापरचिताम् अन्तःकरणनिष्ठितां यतीन्द्रविषयसान्द्रां विनिर्वासाय वासनाम् अभिप्रार्थयमानानां पुत्रक्षेत्रादिसम्पदां कुरुवैराग्यमेवात्र हितकारिन् यतीन्द्रनः यथा पराधानश्चुर्मे भक्तेषु भगवत्यपि तथा लक्ष्मणयोगीन्द्र यावदेहं प्रवर्तय अमोक्षं लक्ष्मणार्य तत्प्रबन्धपरिशीलनैः कालक्षेपोऽस्तु न सद्भिः सहवासमुपेयुषाम् इत्येतत्सादरं विद्वान् प्रार्थना पंचकं पठन् प्राप्नुयात् परमां भक्तिं यतिराजपदाब्जयोः अल्पं च अनपेक्षणीयशरणावारप्यतां मत्कृतं किञ्चित् भूरि भवतीदं यदि गुरून् सम्प्रक्ष्यमे त्यज्यताम् यद्वानन्तमनन्तवैभवजुषोरङ्गक्षमा पल्लवा तदुशान्त्या खलु लक्ष्यतामनुगुणमानीयतां तत्त्वया कालत्रयेऽपि करणत्रयनिर्मिताति पापक्रियस्य शरणं भगवत्क्षमैव सा तत्त्वयैव कमला रमणेऽर्थिता यत्क्षेमस्यैव हि यतीन्द्रभवधृतानां न कर्मणा न प्रजया धनेन त्यागेनैके अमृतत्वमानसु परेण नागं निहितं गुहायां विभ्राजते यतो सन्ति वेदांत विज्ञान सुनिश्चितार्था संन्यास योगादेतया शुद्ध सद्भाते ब्रह्मलोके परंत काले परामृतात् परिमुच्यन्ति सर्वे दहरं विपापमं परवेश्मभूतं यत्पूर्णरीकं पुरमध्यसंस्थं तत्रापि दहरं गगनं विशोकं तस्मिन् यदन्तस्तदुपासितव्यं यो वेदादौ सुरप्रोक्तः वेदान्ते च प्रतिष्ठितः तस्य प्रकृतिलीनस्य यः परसमयेश्वरः अथ यदुचैवास्मिन् सभ्यं कुर्वन्ति यदुच न अर्चिसमेव अभिसंभवन्ति अर्चिसो अहना पूर्यमाणपक्षमापूर्यमाणपक्षादि यान् षट् उदङ्गेति मासान्तान् मासेभ्यः संवत्सरं संवत्सरात् आदित्यम् आदित्यात् चन्द्रमसं चन्द्रमसोऽपि द्युतं तत्पुरुषो अमानवः शयनान् ब्रह्म गमयति एष देव पथो ब्रह्मपथः एतेन प्रतिपद्यमाना इमं मानवम् आवर्तं नावर्तन्ते तत्सुकृतदुष्कृते धुनुते तस्य प्रिया ज्ञातः सुकृतम् उपयन्ति अप्रिया दुष्कृतं स एष सम्प्रसादो अस्मात् शरीरात् समुत्थाय परञ्ज्योतिरूपसम्पद्य स्वेन रूपेण अभिनिष्पद्यते स उत्तमपुरुषः स तत्र पर्येति गच्छत् क्रीडन् रममाणस्त्रिभिर्वा ज्ञातिभिर्वा यानैर्वा नोपजनं स्मरन् इदगुं शरीरं सस्वराट् भवति तस्य सर्वेषु लोकेषु कामचारो भवति सहस्रं वयस्य शासिका सामरस्यं हि सायुज्यं पतन्ति ब्रह्मवादिनः तदोको ग्रज्जलनं तत्प्रकाशितद्वारो विद्या सामर्थ्यात् तस्य जगत्यनुस्मृतियोगात् अर्धानुगृहीतः सदाधिकया पराभिध्यानात् तु तिरोहितं ततो यस्य बन्धविपर्ययो प्रधानक्षेत्रज्ञपतिर्गुणेश संसारबन्धस्थितिमोक्षहेतुः शतं चैका हृदयस्य नाड्यतासामूर्धानमभिनिसृतैका पयोर्धमायनमृतत्वमेति विश्वन्य उत्कर्मणे भवन्ति। हरि ओम शांति शांति शांति। वैश्वानरं याति विवासागत सुषुम्नया ब्रह्मपथेन शोधिषा विद्युत्कल्कोद्धारे रुदस्तात् प्रयाति चक्रं नृपस्य सुमारं ततो विशेषं प्रतिपद्य निर्भय तेनात्मना पुनलमूर्तिरत्परन् ज्योतिर्मयोपायमुपेत्य काले भयात्मनाखं बृहदात्मलिङ्गं घ्राणेन गन्धं रसनेन वैरसं रूपं तु दृष्ट्या शोचनं तथैव श्रोत्रेण चोप्यतेन गुणत्वं प्राणेन चाकुतिमुपैति योगी स भूतसूक्ष्मेन्द्रियसन्निकर्षं मनोमयं दैवमयं विकार्यं संसाद्य गत्या स तेन याति विज्ञानतत्त्वं गुणसन्निरोधं तेनात्मनात्मानमुपैति शान्तम् आनन्दमानन्दमयोवसाने एतां गतिं भागवतीं गतो यः स वै पुनर्नेहपि सज्जतेऽङ्ग एते श्रुतिते नृपवेदगीते त्वयाभिपृष्टे सनातने च एवै पुरा ब्रह्मण आपृष्ट आराधितो भगवान् वासुदेवः वैकुण्ठवर्णनं भागवते तस्मै स्वलोकं भगवान् सवादितः सन्दर्शयामास परं न यत्परं व्यपेतसंक्लेशविमोह साधोषं स्वदिष्टबद्भिर्विबुधैरभीष्टुतं प्रवर्तते यत्र रजस्तमस्तयो सत्वं च मिश्रं न सकालविक्रम न यत्र माया किमुता परे हरेरनुव्रता यत्र सुरासुरार्चिता
श्यामावताता शतभद्रलोचनापि सङ्गवस्त्रा सुहृतशुभेशसः सर्वे चतुर्बाहव उन्मिषन्मणि प्रवेकनिष्कावर्णा सुवर्धसः प्रवालवैदुर्यमृणालवर्धसः परिस्फुरत्कुण्डलमौलिमालिनः भ्राजिष्णुभिर्यः परितो विरभ्यराजते सद्भिमानबलिभिर्महात्मनां विद्योतमानप्रमदोत्तमादिभिः सविद्युतभ्रावलिभिर्यथा नवः श्रीर्यत्र रूपिणी युरुगाय पादयोः करोति मानं बहुधा विभूतिभिः प्रेङ्खं श्रिताया कुसुमाकरानुगर्भिगीयमाना प्रियकर्म गायति ददर्श तत्राखिलसात्ततां पतिं श्रियपतिं यज्ञपतिं जगत्पतिं सुनन्दनन्दप्रबलार्हणादिः स्वपार्षदमुख्यैः परिसेवितं विभुं भृत्यप्रसादाभिमुखं द्रियासवं प्रसन्नासारुणलोचनाननं किरीटिनं कुण्डलिनं चतुर्भुजं पीताम्बरं वक्षशिलक्षितं श्रिया अध्यर्हाणीयासनमासितं परं वृत्तं चतुष्षोडशपञ्चशक्तिभिः युक्तं भवैश्वर्यरितरत्र चाध्रुवैः स्वयेव धामनरममाणवीश्वरं तद्दर्शनाह्लादपरिपूतान्तरो हरिषत्तनु प्रेमभराश्रुलोचन ननाम पादाम्बुजमस्य विसृजयत्पारमंसेन पथादिगम्यते अग्निसूर्यदिवा प्राणशुक्लोराकतरं स्वराट विश्वस्तैष प्राज्ञ तुर्यात्मसमन्वयत् जनो वैलोकये तस्मिन् विद्याकामकर्मभिः उत्साहवचासु गतिषु न वेद स्वां गतिं भ्रमन् इति संचिन्त्य भगवान् महाकारुणिको हरिः दर्शयामास स्वं लोकं गोपानं तमसः परं सत्यं ज्ञानमनन्तं यद् ब्रह्मज्योतिःसनातनं यदि पश्यन्ति मुनयो गुणापाय समाहिता देहावसाने समाहिता यदि पश्यन्ति मुनयो गुणापाय समाहिता ते तु ब्रह्महृदं नीता मग्नः कृष्णेन स्वधृता समाधौ स्थापिता कृष्णेन स्वधृता तद्रिसुर्ब्रह्मणो लोकमेत्रा क्रूरोदयात् अध्यगात् पुरा नन्दादयस्तु तं धृत्वा नन्द परमानन्दनिर्वृताः कृष्णं च तत्र छन्दोभिः स्तूयमानौ सुविस्मिता भगवान् वितारात्रिः शरदोत्फुल्लमल्लिका वीक्ष्यरन्तुं मनश्चक्रे योगमायामुपाश्रितः तदोढुराजः कगुभः करैर्मुखं प्रत्याविलिम्पन्नरणेन सन्तमहि सप्तर्षणीनामुदगात् सुजोमृजनप्रियः प्रियाया एव दीर्घदर्शनः दृष्ट्वा कुमुद्वन्तमखण्डमण्डलं रमाननामं नवकुङ्कुमारुणं वनं च तत्कोमलगोभिरञ्जितं जगौकलं वामदृशां मनोहरं वेति ब्रह्मसुखं विद्यात् ईकामसुखमुच्यते तावे वाणुतमौ यस्मात् सवेणुरिति गीयते पूजयित्वा जगन्नाथं यावज्जीवमतं धृतः य भुक्त्वा मनोरम्यान् भोगान् सर्वान् यथेप्सितान् सुखेन देहमुत्सृज्य जीर्णत्वसमिवोरगः स्थूलसूक्ष्मात्मिकां सेमां विहाय प्रकृतिं द्रुतं सारूप्यम् ईश्वरस्यास्तु गत्वा तु स्वजनैः सह दिव्यं विमानमारुह्य वैकुण्ठं नाम भास्वरं दिव्याप्सरोगणैर्युक्तो दिव्यभूषणभूषितः स्तूयमानसुरगणैर्गीयमानश्च किन्नरैः ब्रह्मलोकम् अतिक्रम्य वीत्वा ब्रह्माण्डमण्डलं विष्णुचक्रेण वैहित्वा सर्वानावरणान् घनान् अतीत्यविरजामासु सर्ववेदश्रवां नदीम् अभ्युद्गच्छद्भिः अभ्यग्रैः पूज्यमानसुरोत्तमैः सम्प्राप्य परं धाम योगिगम्यं सनातनं यद्गत्वा न निवर्तन्ते तद्धाम परमं हरेः तद्विष्णोः परमं धाम सदा पश्यन्ति योगिनः शितांशुकोटिसङ्काशैः सर्वैश्च भवनैर्युतम् आरूढयौवनैर्दिव्यैः पुंभिः श्रीभिः ससङ्कुलं सर्वलक्षणसम्पन्नैः सर्वभूषणभूषितैः अक्षरं परमं व्योमयस्मिन् देवाधिष्ठिता इरापति धेनुमति व्यस्तब्ना सूयवासिनी यत्र गावो भूरि शृङ्गाः सायोध्या देवपूजिता अनन्तविहलोकैश्च तथा तुल्यसुभावहैः सर्ववेदमयं तत्र मण्डपं सुमनोहरं सहस्रस्तूणा सदसि ध्रुवे रम्योत्तरे शुभे तस्मिन् मनोरमे पीठे धर्माद्यै सूरिभिर्युक्ते सहासीनं कमलया दृष्ट्वा देवं सनातनं स्तुतिभिः पुष्कलाभिश्च प्रणम्य च पुनः पुनः प्रहर्षपुलको भूत्वा तेन वालिङ्गितक्रमात् पूजितः सकलैर्भोगैः स्त्रिया चापि प्रपूजितः अनन्तविहगे साध्यैः अर्चितः सर्वदैवतैः तेषाम् अन्यतमो भूत्वा मोदते तत्र देववत् येषु च लोकेषु तिष्ठते कमलापतिः तेषु विदेवस्य नित्यदासो भवेत् सदा दासवत्पुत्रवत् तस्य मित्रवत् बन्धुवत् सदा अश्नुते सकलान् कामान् सा तेन विवक्षिता इमान् लोकान् कामभोगः कामरूपेण संस्मरन् इमान् लोकान् कामभोगः कामरूपेण संस्मरन् सर्वदा दूरविध्वस्तदुःखलेशलवां सकः गुणानुभवज प्रीत्या कुर्याद्दास्यमशेषतः
इममेव परम मोक्षम विदुः परमयोगिनः कांक्षन्ति परमं दास्यम् उक्तमेव महर्षयः हरेर्गुणान् उक्तमेव महर्षयः हरेर्गुणान् येषु येषु च लोकेषु तिष्ठते कमलापति तेषु तेषु विदेवस्य नित्यदासो भवत् सदा दासवत् पुत्रवत् तस्य मित्रवत् बन्धुवत् सदा असुते सकलान् कामान् सह तेन विवस्थिता इमान् लोकान् कामभोगः कामरूपेण संस्मरन् सर्वदा दूरविध्वस्तदुःखलेशलवां सकः गुणानुभवज प्रीत्य कुर्याद्दास्यमशेषतः इममेव परं मोक्ष्यं विदुः परमयोगिनः कांक्षन्ति परमं दास्यम् उक्तमेव महर्षयः हरेर्दास्यैकपरमां भक्तिमालम्ब्य मानवः इहैव मुक्तो राजर्षे सर्वकर्मनिबन्धनैः संचिन्तयेत् भगवतः चरणारविन्दं वज्राङ्कुशध्वजसरोरुहलाञ्छनाढ्यम् उत्तुङ्गरक्तविलसन्नखचक्रवालज्योतिष्णाभिरातमादिहृदयान्धकारं यत्सौधनिःसृतसरित्प्रवरोदकेन तीर्थेन मूर्धिना अधिकृतेन शिव शिवोऽभूत् ध्यातुर्मनस्समलशैलनिशीटवज्रं ध्यायस्थिरं भगवतः चरणारविन्दं जानूद्वयं चलजलोचनया जनन्या लक्ष्याखिलस्य सुरवन्दितया विधातु पूर्वोर्निधाय करपल्लवरोचिषाय संलालितं हृदिविभोरवश्य कुर्यात् ऊरु सुपर्णभुजयोः अधिशोभमानवोजो निधिहतशिखा कुसुमावभासौ व्यालं विपीतवरवासशिवर्तमान काञ्चीकलापपरिरम्बनितं बिम्बं नाभिहृदं भुवनकोशगुहोदरस्तमेत्रात्मयो निधिषणाखिललोकपद्मं व्यूढं हरिन्मणिवृषस्तनयोरमुष्यध्याद्वयं विशुधारमयूखगौरं भक्षोधिवासमृषभस्य महाविभूतेः पुंसां मनोनयननिर्वृतिमा दधानं कण्ठं च कौस्तुभमणेरधिभूषणार्थं कुर्यान्मनस्यखिललोकनमस्कृतस्य बाहुंश्च मन्दरगिरेः परिवर्तनेन निर्णिक्तबाहुबलयनधिलोकपालान् संचिन्तयत् दशशतारमसह्य तेजसङ्घं च तत्करसरोरुहराजांसं कौमोदकीं भगवतो द्वैतां स्मरेत दिग्धामरातिभटशोभितकर्दमेन मालां मधुव्रतवरुधगिरोपगोष्ठां चैत्यस्य तत्त्वममलं मणिमस्य कण्ठे भृत्यानुकम्पितधियः गृहीतमूर्तिर्दयाचिरं भगवतो वदनारविन्दं त्वं भावयोगपरिभावितहृत्सरोजे आस्ये श्रुतेक्षितपथो ननुनाथ पुंसां यद्यद्धियात उरुगाय विभावयन्ति तत्तद्बपुप्रणयसे सदनुग्रहाय सकृत्यदङ्गप्रतिमन्तराहिता मनोमयी भागवतीं तदौगतिं सकृत्यदङ्गप्रतिमन्तराहिता मनोमयी भागवतीं तदौगतिं विद्यातपप्राणनिरोधमजीर्धाभिषेकावृतदानजपे नात्यन्तशुद्धिं लभत्यन्तरात्मा यथा हृदि स्थे भगवत्यनन्ते तस्मात् सर्वात्मना राजन् हृदि स्थं कुरु केशवं म्रियमाणो ह्यवैतस्ततो यासि परां गतिं ज्ञानं परमगुह्यं यद्विज्ञानसमन्वितम् अतिरहस्यं यद्विज्ञानसमन्वितं विद्विधं च तद्ज्ञानं शास्त्रजन्यज्ञानं तेन समन्वितं तद्विज्ञानसमन्वितं सरहस्यं रहस्यमन्त्रार्थसहितं सतदङ्गं च गृहाणगदितं मया एतावदेव जिज्ञास्यं तत्त्वजिज्ञासूनात्मनोऽन्वय व्यतिरेकाव्य सर्वत्र सर्वदा अहमेवासमेवाग्रे नन्यत्तत् सदसत्परं पश्चादहं यदेतत् योगशिष्यते स्वस्यं हरित्यर्थं यत् प्रतीयत न प्रतीयत सात्मनि तद्विद्यादात्मनो मायां यथा वासो यथा तमः यथा महान्ति भूतानि भूतेष्वच्चवदेष्वनु प्रविष्टान्यप्रविष्टानि तथा तेषु न तेष्वहम् एतावदेव जिज्ञास्यं तत्त्वजिज्ञासूनात्मनः अन्वयव्यतिरेकाभ्यां यत् स्यात् सर्वत्र सर्वदा देवर्षि भूताप्तनृणां पितॄणां न किं करो नायमृणी च राजन् सर्वात्मना यः शरणं शरणिं गतो मुकुन्दं परिहृत्य कर्तं स्वपादमूलं भजत प्रियस्य त्यक्तान्यभावस्य हरिः परेश विकर्मयत्वत्पतितं कथञ्चित् धुनोति सर्वं हृदि सन्निविष्टः मनोवशन्येह स्वदेवा मनसा हृदि सन्निविष्टः मनोवशन्येह मनसो नान्यस्य वशं स्वयति भीष्मो हि देव सहसा सह्यनिं जद्वसेतं स हि देवदेवः मत्कामा रमणं जारम् अश्वरूपविदो अवलाः ब्रह्ममां परमं प्रापुः सङ्गाच्छतसहस्रशः तस्मात् त्वमुद्धवोत्सृज्य चोदनां प्रतिचोदनां प्रवृत्तं च निवृत्तं च श्रोतव्यं श्रुतमेव च
मामेकमेव शरणम् आत्मानं सर्वदेहिनां ह्यहि सर्वात्मभावेन मया सह कुतो भयः सर्वेन्द्रियप्राणनियामकः कः जीवो भवति सुरो वा तथान्य कर्ता भवान् च नरदेवतीर्यं रूपो भव कस्य भवेदसारः सुखस्य दुःखस्य च हेतुभूतस्य पापपुण्यस्य च को विधाता सुखस्य दुःखस्य च कश्च भोक्ता संसारसंतारणसाधनं किं श्रीभगवानुवाच स एष जीवो विवरप्रसूति हृदयकुहरे प्रकाशो यस्य प्राणेन घोषेण उपलक्षितो भवति प्राणेन घोषेण गुहां प्रविष्टः मनोमयं सूक्ष्ममुपेत्य रूपं मात्रा स्वरोवर्ण इति स्थविष्टः यथा नलखे नीलबन्धुरुष्माफलेन दारुण्यधिपत्यमानः अणुप्रजातो अभिषसमित्यति तथैव मे व्यक्तिर्यमी वाणी सर्वेन्द्रियप्राणनियामकात्मा तस्य विनारायण वासुदेव न दूरजं तु भगवान् मुरारी सदास्तिदेवहृदयारविन्दे नायं देहो देवानां त्रिलोके कष्टान् कामनारते विडोजां यतपोदीप्यं पुत्रकायेन सत्त्वं शुद्धेते स्म ब्रह्मसौख्यं ज्वलन्तं गुरु न साक्षात् स्वजनो न साक्षात् पिता न साक्षात् जननी न साक्षात् दैवं न साक्षात् न पतिः साक्षात् नमो चार्यसमुपेतमृत्युं जन्माद्यस्य हेतोऽन्वयातिदरतार्थेषु विज्ञस्वराट तेने ब्रह्महृदायादिकवये मुह्यन्ति सूरयः तेजो वारिमृतां यथा विनिमयो यत्र त्रिसर्गो मृषा धाम्ना स्वेन सदा निरस्तकुहकं सत्यं परं धीमहि भवे भवेथा भक्ति सत्यं परं धीमहि धर्म प्रोजितकैतवोऽत्र परमो निर्मत्सराणां सतां वेद्यं वास्तवमत्र वस्तु शिवदं तापत्रयोन्मूलनं श्रीमद्भागवते महामनिकृते किं वा परैरीश्वर सद्योरिदेवरुध्यते पृथिवीस्तद्गणात् निगमकल्पतरोर्गलितं फलं सुखमुखादमृतद्रवसंयुतं पिबत भागवतं रसमालयं मुहुरहो रसिका भूरिभावुका तस्य हवाय तस्य ब्रह्मणोत्साहनाम सत्यमिति तानि हवाय तानि त्रीणि अक्षराणि शक्तियमिति तत् यत् सत् तत् अमृतम् अथ यत्ति तन्मर्त्यम् अथ यद्यं तेन उभे यच्छति तस्मात् अहरः एवं वेद स्वर्गलोकमेति अहमिदमभिवेद्मीत्यात्मवीत्योर्विभेदे यदि भवति तदैक्यं बाह्यमप्येकमस्तु प्रमितिरभिमृषा स्यान्मे अमित्यत्ववादे यदि तदविसहेदं दीर्घमस्मन्मतायुक्तते धर्ममसङ्कल्पात् त्यजा धर्ममयं जया उभे सत्यानृते बुद्ध्या बुद्धिं परमनिश्चयत् आदौ वेदः प्रमाणं श्रुतिरुपकुरुते सेतिहासै पुराणै न्यायै पूर्वमीमांसा न्यायै सार्धं तदर्था विधिमुपरि परीक्ष्यते पूर्वभागः ऊर्ध्वो भागस्तदीयः गुणविभव परीक्षापनैतोत्पदाप्तौ वेद्यो वेदैश्च सर्वैरहमिति भगवन् सेन च व्यासगर्ध कस्मै येन विभासितोऽयमतुलो ज्ञानप्रदीपः पुरा तद्रूपेण जनार्दाय मुनये कृष्णाय तद्रूपेण योगीन्द्राय तदात्मनाथ भगवद्राताय कारुण्यतः तत्शुद्धं विमलं विशोकममृतं सत्यं परं धीमहि धर्मः प्रोजितः सत्यं परं धीमहि भवे भवेथा भक्तिपादयोस्तव जायते तथा कुरु समे देव नाथस्त्वं नयत प्रभो नाम संकीर्तनस्य सर्वपापप्रणाशनं प्रणामो दुःखशमनस्तं नमामि हरिं परं यं ब्रह्मा वरुणेन्द्ररुद्रमरुतस्तुन्वन्ति दिव्यैस्तवैर्वेदैः साङ्गपदक्रमोपनिषदैर्गायन्ति यं सामगाः ध्यानावस्थिततद्गतेन मनसा पश्यन्ति यं योगिनो पश्यन्तं न विदुःसुरासुरगणा देवाय तस्मै नमः पृष्ठे भ्राम्यदमन्दमन्दरगिरिग्रावाग्रकण्डुयनान् निद्रालोहकमठाकृतेर्भगवतः श्वासानिलापान्तुभः यत्संस्कारकलानुवर्तनवशाद्व्यलानिवेनाम्बसां यातायातमतन्द्रितं जलनिधेर्नाद्यापि विश्राम्यति योऽस्योदप्रक्षगादिमध्यनिधने यो व्यक्तजीवेश्वरो यश्रीचेदमनो प्रविशरिषिणा चक्रे पुरस्थिता यं सम्पद्य त्यजा मनुष्यै सुप्तः कुलायं यथा तं कैवल्यनिरस्तयो निमवयं ध्यायत् अजस्रं हरिम् अवसहस्रगीति ध्यायत् अजस्रं हरिम् आश्रिता नाश्रिता एतद्दशकं ये आश्रिताः कालतत्त्वपर्यन्तं नित्यसूरिणां भोग्यभूता भवेयुः कृष्णस्य चरणयुगलस्य उपागमनानुकूलमनसः जप्तव्यं श्रीनाम दृढं नारायण एव रुचिमन्तः सर्वे अधिकारिणः
भगवत प्राप्ति त्वरा ही कस्यचित् भाग्यवशात् भवति। भगवत प्राप्ति त्वरा ही कस्यचित् भाग्यवशात् भवति। भगवत प्राप्त सा एव अलम अद्य मां पदार्थम कृत्वा स्वं मयि अंतःप्रवेशात् तदा मां बहिर्गमनाय संकल्पितवान् किं चिकीर्षु अलाभकाले अलाभस्तेन प्राप्तिकाले प्राप्तिश्चतेन श्रीलक्ष्म्या सह श्रीगरुत्मत उपरि आरुह्य अस्य अपेक्षा प्रकारेण पूर्णतया आगत्य अग्रे आविर्भूय अस्य प्रकृतिसम्बन्धं च छित्त्वा दासानां सङ्घैः सङ्गमिष्यामि कदा इति अविलक्षितप्रकारेण तस्मिन् सङ्घे प्रवेशं प्राप्य मदभिनिवेश निवृत्त्यन्तर्भावितवानसि इति अभिनिवेश निवृत्तिं लब्ध्वा मोक्षं प्राप्तवता इति च अयं स्वं यथा वदत् तथा अस्य श्रमं निवर्त्य अतोऽपि अधिकस्य स्वस्य श्रमस्य निवृत्तिर्यथा स्यात् तथा संश्लेषं कृतवान् इत्याह मार्गं मम त्वच्चरणौ एव शरणं दत्तवानसि तदपि तस्य सर्वस्य कृपैव रक्षतु मा वा रक्षकान्तरशून्योऽहं व्यापारो न कर्तव्यः चिन्ता एव अलम शरणं भवेत् वर्णं भवति चेत् वैकुण्ठप्रद उपकारकः इमम् उपायमध्यवस्य अनेन प्रबन्धेन कालं शिवताम् अधिकारिणां फलवेश कीदृश इति चेत् जितेन्द्रियत्वम् आरभ्य कैङ्कर्यसिद्धिपर्यन्तं सर्वम् उपायफलं प्रथमम् अवगाहनसमये जितेन्द्रियेण उपायो अनुष्ठेय उपासकानां जितेन्द्रियत्वम् उपायफलम् अस्य अधिकारिणः कथम् इदं ज्ञायते इति चेत् अज्ञाननिवृत्तिमत्यानन्दं दत्तवान् असि इति भक्त्युत्पत्तिरपि तेनैव उत्पन्नाया भक्तिर्वृद्धिश्च कथमिति चेत् महानुरागं समुद्रतुल्यतया वर्धितवान् असि मेघसदृशविग्रहशाली श्रीकृष्ण इति स एव वर्धकः वृद्धिसीमा का इति चेत् मदविनिवेश निवृत्ति यथा स्यात् तथा संश्लेषं कृतवान् असि इति स्ववाचा उक्ततया शरीरसम्बन्धं दूरीकृतदेशविशेषं प्राप्य संश्लिष्य समाप्तिं करोत् ज्ञानप्रदो भगवत्प्रसाद एव मोक्षप्रदश्च। श्रीमहामणिमण्डपे लक्ष्य सह नारायणेन सम्भाविते सति अन्तःप्रविश्य महानन्ददासैः सह स्थितिरेव मोक्षः। अन्तःप्रविश्य महानन्ददासैः सह स्थितिरेव मोक्षः। अन्तःप्रविश्य महानन्ददासैः सह स्थितिरेव मोक्ष। देवतामृतं लब्ध्वा यथा तृप्येयुः तथा नित्यसूरयः मुक्तात्मानं लब्ध्वा प्रसन्ना भवेयुः। अत्रत्येन अस्माकं सूर्ये फलम् अवश्यं भवेत् इति। सूर्ये प्रवृत्तिरेव अस्माकं प्रवृत्ति फलयत्नं यथा तेन परतन्त्रं तथा हरे स्वरूपमिति जानीहि तव कार्यस्य ते मयि अधिकारिणि ते शोककारणं सर्वथा नहि इति भावं च सम्प्रोक्तं मा शुच इति शाब्दिकं श्रीनारायणपारतन्त्रमतिमज्जीवेतु तत्किल्बिषं सर्वं नश्यति पुण्यजातमखिलं सिद्धं च कृष्णं फलं सर्वो नश्यति निग्रहो भगवतः सर्वां विधत्ते दयां संसारस्य निवृत्तित्वयि भगवान् दत्ते सुसेवा फलं संभाव्यमान बुद्धिपूर्वोत्तराघेण संजात शोकः कश्चित् तदवीक्षमा विषयः करणीय इति प्रार्थनीय प्रार्थितः चेत् भगवान् तदवीक्षमा विषयं करोति। अनेन मा शुचः इत्यस्यैव बुद्धिपूर्वोत्तरागमनिवर्तकत्वे प्रमाणत्वात् प्रमाणाभावो भक्त्यदि प्रसङ्गस्य प्रत्युक्तः। अत एव हि भाष्यकाराः कृतान् क्रियमाणान् करिष्यमाणां च सर्वान् अशेषतः क्षमस्व इति प्रार्थितवन्तः। अत्र करिष्यमाण शब्दो अबुद्धिपूर्वोत्तरागमात् विषयते संकोच स्यात् तस्मात् शोकजनक सर्वपाप विमोचकत्वं प्रपत्तेः सम्प्रतिपन्नम् उपायान्येतरे सर्वे हरिस्तुरस्य गोमतः भगवत्कृपामेव उत्तारकत्वेन अध्यवस्य भगवत्प्राप्तिरूपतीरप्राप्ति उपयुक्तकालचिन्तनं कुर्वन्ति सारज्ञाः प्रपन्नानां विभक्तिस्तु निर्हेतुककृपो भवा आर्तिरूपा भक्तिस्तु प्राप्तिर्भगवतः पूर्वं भाव्यफलस्वरूपिणी भोजनात् पूर्वभावी च्युत सदृशं विलक्षणा भुक्त्वा नाशमिच्छित पापं कृपैव विनाशितं स्वाधीनीकृतजीवेषु कस्मैचिन् मोक्षदो भवेत् संसारादिचान्यासु स्वेच्छैव जनार्दनः। अत्र हेतुः अमृग्यः स्यात् गुरुहृत्कृन् मनोवचः प्रोक्तं सुन्दरजामात्रा न शङ्कात्रा अस्ति कस्यतु प्रारब्धनाशो हि भवेत् तदैवम् आर्तिरेदा स्यात् भगवत्प्रसादात् आर्तिषु चोक्ता जगति जिहासा प्रेप्सा हरौ देह विनाशिका सा। हरिः ओं सहस्रशीरेखा भृगः सहस्राक्ष सहस्रपाक्ष भूमिगुं सर्वदिकृत्वा तत्तिष्ठब्दसाङ्गुलं पुरुष एवेदगुं सर्वं जगभूतं दत्त्वाव्यमुपामततो देशान्तु देशन्येनातिरोहति एतावान् च महिमातो जायां स भूर्गः बाधौ च विश्वभूतानि
त्रिपादस्य अमृतं दिवि त्रिपादूर्ध उदयपुरुषपादस्य यावत् पुनः ततो विक्वं व्यक्रामच्छः सनानसने अभि ततो विरणजायते विराजो अधिपुरुषः स जातो अतिरिचन पश्चात् भूमिमतो पुरः तस्माद्यन्यत् सर्वभूतः संभृतं प्रगदाज्यं पशुक्तं चक्रे नारण्यग्राम्यां सय तस्माद्यन्यत् सर्वभूतः ऋचः साङ्गानि जन्निरे सन्दागुषि जन्निरे तस्मादजायत तस्मादस्व अजायन्त जे केचो भया ततः गावः जनिरे तस्मात् जाता अजावयः तम जन्यम रेखि प्रोक्षण गुरुघम जातमग्रतः तेन देवा अयजन तजाध्यारिकाय छय जतुरुघम व्यदाधुः कतिदा व्यकल्पाय न मुखं किमस्तं किमस्याचित् बाहु किमूरुपाद उच्यते ब्राह्मणो च मुखमासीत् बाहु राजन्याक्रियतः पूर्वतदस्य यद्वैश्यः पद्यागुंसूत्व अजायत चंद्रमा मनसो जातः चक्षुः सूर्यो अजायत श्रोता वायुश्च प्रणश्च मुखा दग्निरजायत नाभ्य आसीदन्तरिक्षगुं शिरेष्वद्यौ समर्दोपद्या भोगिर्दिशा तथा लोकान् कल्पायन् जत्पुरुषेणाविखादेवा जन्मतः न तपसन्तो च सीता च ग्रीष्मयित्वा शरदभिः सप्तास्यासन् परिधाय स्त्रीः सप्तसमिधाः कृताः देवा जजनन्तं नाम्ना अवजनन् पुरुषं पशुं जन्येन जन्यमायजन्त देवास्तानि धर्माणि प्रथमान्यासन्ना ते हनाकं महिमाना सतं तद्यत्र पूर्वे साध्यासन्ति देवाः अभ्यासंभरतः पृथिवीरसा च विश्वकर्मणः समवर्तताग्रे तस्य तृष्टाभिदधद्रूपमेति तन्मर्तस्य देवतमाजानमग्रे वेदाहमेतं पुरुषं महान्तमादित्यवर्णं तमसा परस्तात् तमेव विदित्वामृत्युमेति नान्यः पन्था अयनाय विद्यते प्रजापतिश्चरति गर्भे अन्तः अजायमानो बहुधा विजायते तस्य योनिं परिपश्यन्ति धीराः तस्मिन्नः तस्थुर्भुवनानि विश्वाज्यो देवेभ्य आतपतिजो देवानां पुरोहितः पूर्वो जो देवेभ्यो जातो नमो रुचाय ब्राह्मणाय रुद्रं ब्राह्मणं जनयन्तो देवा अग्रे तदब्रुवन्न जसद्वैवं ब्राह्मणो विद्यात् तस्य देवा असन्वस्य श्रीश्चते लक्ष्मी च पदन्याहु अहोरात्रे पार्थिवे नक्षत्राणि अस्मिनो व्याप्तम् ईशन्निघाणमं वैघाण सर्वलोकं वैघाण हरिः ओं शान्ति शान्ति शान्तिः हिरण्यवर्णं हरिणीं सुवर्णरजतश्रियां चन्द्रां हिरण्मयं लक्ष्मीं जातवेदो महावः तां महावः जातवेदो लक्ष्मीमनुपगामिनीं यस्यां हिरण्यं बिन्देयं गातमस्वं पुरुषाणाम् अस्तु गुरुवां रथमध्याम् अस्तिनादप्रबोधिनीं श्रियं देव्यं उपमये श्रीर्मादेवी सुषतां कां सुरक्षितां हिरण्यं प्राकारं आर्द्रां द्रवन्तीं तृप्तां तर्पयन्तीं पद्मे स्थितां पद्मवर्णं तां योगवय श्रीं चन्द्रां प्रवासां ऋषिजा द्रवन्तीं श्रियं लोके देवदृष्टामुदारां तां पद्मनीं शरणमहं प्रपद्यालक्ष्मीर्मेण सुतां त्वां वृणे आदित्यवर्णे तव सोऽधिजातो वनस्पतिस्तव वृक्षोदबिल्वः तस्य फलानि तव सानुदन्तु मायान्तराय च वैहालक्ष्मीः उपैतु मां देव सदर्पितमणिना सह प्रादुर्भूतोऽस्मि राक्षसे कीर्तिमृत्यु ददातु मे श्रुतिवासमलां ज्येष्ठाम् अलक्ष्मीं नाशयामि अभूतिमसपरितः सर्वां निर्णुतमे गृहात् गन्धद्वारां दुरादर्शां नित्यपुष्टां करीषणीम् ईश्वरीं सर्वभूतानां तां यो भवय श्रियं मनसः काममाकृतिं वाचः सत्यवशी मयि पशूनां रूपमन्नस्य मयि श्रीश्रयतां यशः कर्दमेन प्रजाभूता मयि सम्भवकर्दम श्रियं वासा मे कुले मातरं पदमालिनीम् आपः श्रियं स्निग्धानि चिगलितवस मे गृहे निजदेव्यं मातरं श्रियं वासा मे कुले आर्द्रां पुष्करिणीं पुष्टिं पिङ्गलां पदमालिनीं चन्द्रां हिरण्मयं लक्ष्मीं जातवेदो महावः आर्द्रां यः कर्णीं यष्टिं सुवर्णां हेममालिनीं सूर्यां हिरण्मयं लक्ष्मीं जातवेदो महावः तां महावः जातवेदो लक्ष्मीमरभगामिनीं यस्यां हिरण्यं प्रभूतं गावोदास्यन्तिन्देयं पुरुषाणां महादेव्यै च विद्महे विष्णुपत्न्यै च धीमहि तन्नो लक्ष्मीं प्रचोदयात् भीषास्मद्वातः पवदेवी सुदेवी सूर्यः भीषास्मादग्निश्चन्द्रश्च मृत्युर्धावति पञ्चमः क्षभ्रा आनन्दस्य मीमागुंसा भवति विवास्यात् साधुविवाध्यायकः आशितो दृढितो बलिष्ठः तस्य पृथिवी सर्वापि तस्य पूर्णा स एको मानुषानन्दः ते शतं मानुषानन्दः स एको मनुष्यगन्धर्वाणामानन्दः ते शतं सुरो ते कामः तस्य ते शतं मनुष्यगन्धर्वाणामानन्दः स एकः पितॄणां चिरलोकलोकानामानन्दः श्रोत्रे कामः तस्य ते शतं पितॄणां चिरलोकलोकानामानन्दः स एक आजनजानां देवानामानन्दः श्रोत्रे कामः तस्य
ते शतमाजनजानां देवानामानन्दः स एकः स एको देवानामानन्दः श्रोत्रेषु च कामः तस्य ते शतं देवानामानन्दः स एकः स एको इन्द्रस्यानन्दः श्रोत्रेषु च कामः तस्य ते शतम् इन्द्रस्यानन्दः स एकः बृहस्पतेरानन्दः श्रोत्रेषु च कामः तस्य ते शतं बृहस्पतेरानन्दः स एको प्रजापतेरानन्दः श्रोत्रेषु च कामः तस्य ते शतं प्रजापतेरानन्दः स एकः ब्रह्मणानन्दः श्रोत्रेषु च कामः तस्य सश्चायं पुरुषे सभादिते स एकः स एवं तस्मान् लोकात् प्रेत्य एतम् अन्नमयम् आत्मानमाप्नोति एतं प्राणमयम् आत्मानमवसंक्रामति एतं मनोमयम् आत्मानमवसंक्रामति एतं विज्ञानमयम् आत्मानमवसंक्रामति एतम् आनन्दमयम् आत्मानमवसंक्रामति तदपेश श्लोको भवति यतो वाचो निवर्तन्ते अप्राप्य मनसा सह आनंदम भ्रमणो विद्वान् न विवेति कुतः चलेति यतगुं हवा न तपति किमहं साधुना करवं किमहं पापम अकरवमिति च एवं विद्वान् एते आत्मानं स्पृणुते उभे एव एते आत्मानं स्पृणुते एवं वेदयत्युपनिषद् सह न भवतु सह न भुनक्तु सह वीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै हरि ओं शांति शांति शांति। सहोवाच नवारे पत्युः कामाय पतिप्रियो भवति आत्मनस्तु कामाय पतिप्रियो भवति अस्य अहं प्रियो भवानि इति पतिसंकल्प साफल्याय पत्नीं प्रति पतिप्रियो न भवति अपितु अस्य अयं प्रियो भवतु इति भगवत्संकल्प साफल्याय पत्नीं प्रति पतिप्रियो भवति नवारे जायायि कामाय जाया प्रिया भवति आत्मनस्तु कामाय जाया प्रिया भवति नवारे पुत्राणां कामाय पुत्रा प्रिया भवन्ति आत्मनस्तु कामाय पुत्रा प्रिया भवन्ति नवारे वित्तस्य कामाय वित्तं प्रियं भवति आत्मनस्तु कामाय वित्तं प्रियं भवति नवारे ब्रह्मण कामाय ब्रह्म प्रियं भवति आत्मनस्तु कामाय ब्रह्म प्रियं भवति नवारे क्षेत्रस्य कामाय क्षेत्रं प्रियं भवति आत्मनस्तु कामाय क्षेत्रं प्रियं भवति नवारे लोकानां कामाय लोका प्रिया भवन्ति आत्मनस्तु कामाय लोका प्रिया भवन्ति नवारे देवानां कामाय देवा प्रिया भवन्ति आत्मनस्तु कामाय देवा प्रिया भवन्ति नवारे भूतानां कामाय भूतानि प्रियाणि भवन्ति आत्मनस्तु कामाय भूतानि प्रियाणि भवन्ति नवारे सर्वस्य कामाय सर्वं प्रियं भवति आत्मा बारे द्रष्टव्य श्रोतव्य मंतव्य निर्यासितव्य मैत्रेयी आत्मनो वा अरे श्रवणेन दर्शनेन भक्त्या विज्ञानेन इदगं सर्वं विदितं भवति इदं सर्वं प्रियं भवति परमात्मनो दर्शनात्मक विज्ञानेनैव सर्वं विदितं भवति सर्वं प्राप्तं भवति। हरि ओं शांति शांति शांति। जन्म काले हरिणे जितासु ते जन्मतः सात्विकवृत्तश्च ततो भवन्तो हरिभक्तभक्ता तद्भक्तसेवां विदधन्मनुजा ततश्च तत्त्वार्थविदां गुरूणां सत्सेवया तात्विकसा सूक्तिकास्था ततो हि नारायण सत्कथायां श्रोतुं रुचिः स्यात् सततं तदैव तयैव कालं नितरां शिवन्त जीवन्त एव फलिते मुक्त्वा तत्रापि मुक्तस्थितदेशिकेषु कर्तव्यता मध्य निवेदयामि यविर्ममाचार्यकृतोपकारा भृङ्गारमन्तां हृदयारविन्दे श्रीभगवानुवाच ऊर्ध्वमूलमदशाखमश्वत्थं प्राहुरभ्यं सन्नां शेषपर्णानि यस्तं वेद स वेदविद् अधस्थोर्ध्वं प्रसिद्धा तस्य शाखा गुणप्रवृद्धा विषयप्रवाला अधस्थमूलानि निसन्ततानि कर्मानुबन्धीनि मनुष्यलोके न रूपमस्य तथोपलभ्यते नान्तो न चादिर्न प्रतिष्ठा अश्वत्थमेनं सुविरूढमूलमसङ्गशास्त्रेण दृढेन चित्वा ततः पदं तत्परिमार्गितव्यं यस्मिन् कथा न निवर्तन्ति भूय तमेव चाद्यं पुरुषं प्रपद्यते यतः प्रवृत्तिप्रसिता पुराणी निर्माणमोहादितसङ्गदोषा अध्यात्मनित्या विनिवृत्तकामा द्वन्द्वैर्विमुक्ता सुखदुःखसङ्गैर्गच्छन्ति मूढा पदमव्ययं तत् न तद्भासयते सूर्यो न सुजाङ्को न पावक यद्गत्वा न निवर्तन्ते तद्धाम परमं मम ममैवांशो जीवलोके जीवभूतसनातन
मनसष्ठानींद्रियाणि प्रकृति स्थान कर्षति शरीरम यदवाप्नोति यच्चा प्रतिक्रामति ईश्वरः गृहीत्वैतानि संयाति वायुर्गन्धानिवासयत् श्रोत्रं चक्षुस्पर्शनं च रसनं घ्राणम् एव च अधिष्ठाय मनश्चायं विषयानुपसेवते उत्क्रामन्तं स्थितं वापि भुञ्जानं वा गुणान्वितं विमूढानानुपश्यन्ति पश्यन्ति ज्ञानचक्षुषा पश्यन्तो योगिनः चैनं पश्यन्त्यात्मन्यवस्थितं यतन्तोप्यकृतात्मानो नैनं पश्यन्ति चेतसः यदादित्यगतं तेजो जगद्भासयतेऽखिलं यच्चन्द्रमसि यच्चाग्नौ तत्तेजो विद्धि मामकं गामाविशत भूतानि धारयाम्यहं ओजसा पुष्णामि चौषधी सर्वा सोमो भूत्वा रसात्मकः अहं वैश्वानरो भूत्वा प्राणिनां देहमाश्रित प्राणापानसमायुक्त पचाम्यन्नं चतुर्विधं सर्वस्य चाहमृति निविष्टः मत्तस्मृतिर्ज्ञानमपोहनं च वेदस्य सर्वैरहमेव वेदः वेदैश्च सर्वैरहमेव वेद्यवेदान्तकृद्येदविधेयस्य विधैव चाहं द्वाविमौ पुरुषौ लोके क्षरश्चाक्षर एव च क्षरः सर्वाणि भूतानि कुटस्थो अक्षर उच्यते उत्तम पुरुषस्थो अन्यः पूर्वः परमात्मेत्युदाहृतः यो लोकत्रयमाविश्य विवर्तव्य ईश्वर तस्माक्षरमतीतोऽहम् अक्षरादपिचोत्तमः अतोऽस्मि लोके वेदे च प्रसिद्धपुरुषोत्तमः अतोऽस्मि लोके वेदे च प्रसिद्धपुरुषोत्तमः अतोऽस्मि लोके वेदे च प्रसिद्धपुरुषोत्तमः निदान सब अतश्च पुरुषोत्तमः वत्सल्यत भय प्रधान समयत अर्धाति निर्वापणात् औदार्यत वशोषणात् गणित श्रेय पद प्रापणात् सेभ्य श्रीपतिरेकैव जगतां एते भवन् साक्षिणः प्रह्लादश्च विभीषणश्च कल्याण पाञ्चाल्याल्या ध्रुव प्रह्लादस्ति यदीश्वरो गतः हरिः सर्वत्र मे दर्शय कम्बे चैवमिति ब्रुवन्तमसुरं तत्र विराजिद्धरि भक्ष्यस्तस्य विदारायण निजनगर्वात्सल्यमापादयन् अर्धत्राणपरायण च भगवान् नारायणो मे गतिः श्रीरामौत्र विभीषणो मनघोरक्षो भयादागतः सुग्रीवान्वयपालयिनमधुना पौलस्त्यमेवागतम् इत्युक्त्वा भयमस्य सर्वविदितं यो राघवो दत्तवान् अर्धत्राणपरायण च भगवान् नारायणो मे गतिः नक्रग्रस्तपदं समुद्धृतकरं ब्रह्मादयो सुधा रक्षन्तामिति दीनवाक्यकरणं देवेषु शक्तेषु यः मा वैशरीतस्य नक्रहनने चक्रायुधश्रीधरौ अर्धत्राणपरायणस्य भगवान् नारायणो मे गतिः भोः कृष्णाच्युत भोः कृपालय हरे भोः पाण्डवानां सखे क्वासि क्वासि सुयोधनादिभरितां भो रक्ष मातुराम् इत्युक्तो सैवस्त्रसंवृततनुर्योपालय द्रौपदीम् अर्धत्राणपरायणस्य भगवान् नारायणो मे गतिः यत्पादाब्जनघोतकं त्रिजगतां पापौ गविध्वंसनं यन्नामामृतपूरकं सपिव्रतां संसारसन्तारकं पाषाणोऽप्यदङ्घ्रिपद्मरदशा सापन्मनिर्मोचितो अर्थत्राणपरायणस्य भगवान् नारायणो मे गतिः पित्रा भ्रातरमुत्तमासनगतं यौक्तानुपादिर्ध्रुवो दृष्ट्वा तत्सममारुरुक्षुरधिकं मात्रावमानं गतः यं गत्वा शरणमेधावतवसायमादृशिमासनम् अर्थत्राणपरायणस्य भगवान् नारायणो मे गतिः कावेरी हृदया विरामपुलिने पुण्यजगन्मङ्गले चन्द्रां भोजवती तटे परिसरे दात्रा समाराधिते श्रीरङ्गे भुजगेन्द्रभोगशयने ते सदा यः पुमान् अर्थत्राणपरायणस्य भगवान् नारायणो मे गतिः। अब इसके बाद विष्णु सहस्रनाम पारायण आलवनार स्तोत्र प्राणायाम इति नित्यानुसंधेयम प्रातः नित्यानुसंधेयम मोक्ष भी यही है। टूटे फूटे शब्दों में आप लोग शुद्ध करके पाठ नित्य करें। इसकी परंपरा आप लोग सुरक्षा करते रहें। भगवान का सबसे बड़ा कैंकर्य होगा यही बता करके आज समाप्त कर रहा हूँ। कल का विषय अर्थ अभी नहीं बताया, समय रहेगा कभी शरीर साथ देगा भगवान की कृपा होगी तो बताएंगे, नहीं तो इसी से संतोष करके आप अन्य महात्माओं से इसी विषय को श्रवण करते रहेंगे। श्री लक्ष्मी हरि वैकुंठनाथ भगवान को जय।